नमः कृष्णाय नीलाय सिखिखण्डनिभाय च नमो नीलमधूकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानका नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुदार्ताय नित्यतृप्ताय ते नमः नमो घोराय रौद्राय भीषणाय कराळिने नमो दीर्घाय शुष्काय कालदंष्ट नमोऽस्तु ते नमोऽस्तु घोररूपाय दुर्नीक्षाय ते नमः नमस्ते सर्वभक्षाय वलीमुखाय नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्वरो भयदायिने अधो दृष्टे संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निष्प्रभाय नमो नमः तपसा ज्ञानदेहाय नित्ययोगरताय च ज्ञानचक्षुर्नमस्तेऽस्तु काश्यपात्मजसूनवे तुष्टो ददासि राज्यं तं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्यच्च सिद्धविद्याधरो रगाः त्वया वा लोकिताः सौरे दैन्यमाश्रु वज्रन्ति ते ब्रह्मशक्रो यमत्स्यैव मुनयः सप्ततारकाः राज्यभ्रष्टाः पतिं तीहा तव दृष्ट्यावलोकितः त्वयावलोकितास्तेऽपि नासं यान्ति समूलतः प्रसादं कुरु मे सौरे प्रणत्वाहित्वमर्जितः श्रीशिनेच्छरमन्त्रम् ॐ ह्रीं श्रीं ग्रहचक्रवर्तिने शनेच्छराय क्लीं ऐं सः स्वाहा